ओ, नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखनाय नमस्ते मखदातिने कुमारे गुरुवे नित्यं नीनग्रीवाय वेतसे विलोहिताय धुन्द्राय व्याधिने निपराजिते <laughs> त्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे मन्त्रे गोप्त्रे त्रिनेत्राय व्याघ्राय चतुरेदसे अचिन्त्यायाम्बिका भात्रे सर्वदेवस्तुताय च वृषभध्वजाय मण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सलीले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सत्याय भूतानुप्रभवे नमः पञ्चवक्त्राय शिवाय शङ्कराय शिवाय च नमोऽस्तु वाचस्पत्ये प्रजानां पतये नमः नमो विश्वस्य पतये महातां पतये नमः नमः सहस्रशीर्षाय सहस्रभुजमन्द्वये सहस्रनेत्रे पादाय नमः सांख्याय कर्मणे नमो हिराण्यवर्णाय हिराण्यकवचाय च नोकम्पिने नित्यं विद्यतां नो वरः प्रभो एवं स्तुत्वा महादेव वासुदेवा सहा प्रसादयामासं तदा शस्त्रोपलब्धये